चिन्तितवन्तः पठितवन्तः। तदनन्तरं पुनः सः तस्य धनसम्पादनविषये धनस्य महत्त्वं सः प्रतिपादितवान्। अनन्तरं पुनः धनसम्पादनस्य उपायः चिन्तनीयः इति उक्तवान् सः वणिक्पुत्रः। तदनन्तरं सः सः एतत् चिन्तितवान्, अर्थात् अन्ततो गत्वा तस्य एतदेव वयम् अन्तिमदिने वयं दृष्टवन्तः, वाणिज्यमेव यदा सप्तविध अर्थागममार्गाः सन्ति इति उक्तं। सप्तविध वित्तागममार्गाः इति तत् गतकक्षायां वयं दृष्टवन्तः। तत्र भिन्नभिन्नविषयाः आसीत्, अहं विवरणं न करिष्यामि तस्य। ततः सः वाणिज्यं चितवान्, अर्थात् वाणिज्येन अतिरस्कृतः अर्थलाभः स्यात् इति तत्र एकं श्लोकमपि उक्तवान् सः। तत्र अन्य तत्र समस्याः का इति, कृषिकार्ये का समस्या, अन्यत्र का समस्या इति भिन्नभिन्नसमस्याः अपि सः उक्तवान्। तदनन्तरं पुनः अग्रे सः वाणिज्यविषये इदानीं तस्य चिन्तनं चलति, तस्मिन् विषये इदानीं प्रतिपादयति अद्य। ततः वयम् अग्रे गच्छामः। सः वदति, पश्यतु, इतः द्रष्टव्यमस्ति। एतावत्पर्यन्तं वयम् उक्तवन्तः वाणिज्यम् एवमस्ति, तच्च वाणिज्यं सप्तविधम् अर्थागमाय स्यात् इति सः उक्तवान्। तद्यथा गान्धिकव्यवहारः, निक्षेपप्रवेशः, गोष्ठिककर्म, परिचितग्राहक आगमः, मिथ्याक्रयकथनं, तदनन्तरं पुनः कूटतुलामानं, पुनः देशान्तरभाण्डानयनं च इति तत्र व्यापारः सप्तधा। सप्तप्रकारस्य व्यापाराणां विषये सः अत्र उक्तवान्। तत्र किं किम् अस्ति, तत्र गान्धिकव्यापारः, पुनः किमस्ति गान्धिकव्यापारः, तदहं गतवर्गे उक्तवान् इति चिन्तयामि। सुगन्धद्रव्यादीनां विक्रयणं, तदनन्तरं निक्षेपप्रवेशः। निक्षेपप्रवेशः इत्युक्ते व्याजस्य कृते धनदानं, कुसीद इति उक्तवान्। गोष्ठिककर्म इति उक्तवान्। गोष्ठिककर्म इत्युक्ते राजभण्डारादीनाम् अध्यक्षः कार्यकरणं। कूटतुला मिथ्या परिचितग्राहक आगमः इति उक्तवान्। परिचितानां ग्राहकाणां यदा आगमनं तेन विक्रयणम् इति, परिचितानां ग्राहकाणां निरन्तरसमागमः। तदनन्तरं पुनः मिथ्याक्रयकथनं। मिथ्याक्रयकथनम् इत्युक्ते अल्पमूल्यस्यापि वस्तुनः अधिकमूल्येन विक्रयणम्, अल्पमूल्यस्यापि वस्तुनः महार्घत्वेन कथनम् इति मिथ्याक्रयकथनं। पुनः कूटतुलामानम् इति उक्तम्। कूटतुलामानम् इत्युक्ते कपटतुलया मानं, यत्र मापनं भवति तत्र कापट्यं करोति, तत्र तुला भवति, तत्र कापट्यं कृत्वा धनसम्पादनम्। अन्तिमः उपायः देशान्तराद् भाण्डानयनं च इति। देशान्तराद् भाण्डानयनम् इत्युक्ते तत् सामान्यतः इदानीमपि सर्वत्र प्रचलति। भिन्नभिन्नप्रदेशेभ्यः वस्तूनि आनीय तस्य विक्रयणम् इति देशान्तराद् भाण्डानयनं च इति। एवं षट् प्रकाराणां किमस्ति, षट् प्रकाराणां वाणिज्यमस्ति। भवन्तः पश्यतु, कथा अस्ति, कथायामपि तत्र कीदृश कार्याणि वदन्ति इति पश्यतु। तत्र षट् प्रकारस्य वाणिज्य प्रतिपादनं कृतवान्। एतत् सर्वं वाणिज्यस्य भिन्नभिन्नमार्गाः। तत्र इदानीं सः किम् इच्छति, तस्य मनः कुत्र गच्छति इति वयं पश्यामः। सः तस्मिन् विषये वदति, देशान्तरभाण्डानयनं चेति। सः रात्रौ निद्राकाले स्वप्ने यदा निद्रातः पूर्वं सः चिन्तनं करोति इति वयं तद्दिने दृष्टवन्तः। यदा भोजनोत्तरं सः शयनं कुर्वन् एतत् सर्वं चिन्तयन् अस्ति। तत्र किमस्ति, पण्यानां गान्धिकं पण्यं किमन्यै काञ्चनादिभिः यत्रैकेन च यत्क्रीतं तच्छतेन प्रतीयते। एकैकस्य व्यवसायस्य महत्त्वं प्रतिपादयति, अथवा तस्य किं वदति, गुणदोषचिन्तनं। पण्यानां गान्धिकं पण्यं किमन्यैः काञ्चनादिभिः यत्र एकेन च यत्क्रीतं तच्छतेन प्रतीयते। निक्षेपे पतिते हर्म्ये श्रेष्ठी स्तौति स्वदेवतां
निक्षेपी म्रियते म्रियते तुभ्यं प्रदास्यामि उपयाचितं। यदा प्रथममस्ति गान्धिकं पण्यं, गन्धवस्तूनां विक्रयणं। तत्र सः वदति यत्र एकेन यत् क्रीतं तत् शतेन विक्रीयते। यत्र एकेन यत् क्रीतं तत् शतेन विक्रीयते, तत् गान्धिकं पण्यानां पण्यम्। अर्थात् व्यवसायानां व्यवसायः सः। अर्थात् एकेन यत् एकरूप्यकेण यत् क्रीतं तत् शतरूप्यकेण विक्रयणं भवितुं शक्नोति। तेन कारणेन तद् गान्धिकं पण्यं नाम कीदृशमस्ति? पण्यानां पण्यमस्ति। पण्यानां पण्यम् इत्युक्ते तत्र गान्धिकं पण्यं नाम पण्येषु सुगन्धद्रव्यादीनां विक्रयणं नाम अत्यन्तं श्रेष्ठम् इत्यर्थः। तदनन्तरं यतः तस्मिन् व्यवहारे एकेन क्रीतं द्रव्यं शतेन विक्रीयते, शतेन विक्रीयते। पश्यतु, यत्र एकेन च यत् क्रीतं तत् शतेन प्रदीयते इति एकम्। तदनन्तरं पुनः द्वितीयमस्ति। द्वितीयं किमासीत् अस्माकं विषयः? द्वितीयविषयः आसीत् निक्षेपप्रवेशः। निक्षेपप्रवेशे का समस्या अस्ति? सः वदति निक्षेपे पतिते हर्म्ये। अर्थात् किं भवति? निक्षेपे पतिते हर्म्ये अनन्तरं किं भवति? श्रेष्ठी स्तौति स्वदेवतां। यदि एकवारं निक्षेपं यदा स्वहस्तम् आगच्छति अन्यस्य, तर्हि निक्षेपे पतिते हर्म्ये श्रेष्ठी व्यवसायी किं करोति? स्तौति स्वदेवतां। स्वदेवतां प्रति किं स्तौति? यदा भवन्तः ऋणं स्वीकर्तुं गच्छन्ति चेत् एतं श्लोकं स्मरतु। यदा सर्वदा ऋणं स्वीकर्तुं गच्छति एषः श्लोकः स्मर्तव्यः। किमस्ति? निक्षेपे पतिते हर्म्ये श्रेष्ठी स्तौति स्वदेवतां, निक्षेपे निक्षेपी म्रियते तुभ्यं प्रदास्यामि उपयाचितम्। अर्थात् यदि निक्षेपं यः करोति सः मृतः भवति चेत् अहं भवते यत्किमपि अस्ति तत् ददामि। अर्थात् उपयाचितं ददामि। उपयाचितम् इत्युक्ते उपहारं ददामि इति इष्टदेवतां प्रति प्रार्थयति। कारणं निक्षेपी यदि मरणं प्राप्नोति तत्सर्वं तस्य स्वकीयं भवति इति निक्षे श्रेष्ठिनः एवं चिन्ता भवति निक्षेपे। तृतीयं किमस्ति? तृतीयमस्ति गोष्ठिककर्म। गोष्ठिककर्म इत्यत्र किं भवति? गोष्ठिककर्म नियुक्तः श्रेष्ठी चिन्तयति चेतसा हृष्टः, वसुधा वसुसम्पूर्णा मयाद्य लब्धा किमन्येन। राजाधिकारे अस्ति, राज्ञः कोशस्य रक्षणं करोति। कः? गोष्ठिककर्म नियुक्तः। गोष्ठिककर्म नियुक्तः इत्युक्ते राजकोषादीनां रक्षणं, मैनेजर् इत्यादिकं भवति, प्रबन्धकः। सः स्वयं चिन्तयति किम्? अरे एतावत् धनं पूर्णं मम हस्ते एव अस्ति, किमर्थम् इदानीं मया अन्यत् सम्पादनीयम्? अहमेव राजाकारस्य कोषाध्यक्षः, तर्हि इदानीं मया अन्यत् किं सम्पादनीयम्? एतदेव गोष्ठिककर्म नियुक्तः श्रेष्ठी चेतसा हृष्टः चिन्तयति, बहु आनन्दितः भूत्वा चिन्तयति। किं चिन्तयति? अर्थात् इदानीं मया किमपि न सम्पूर्णं चिन्तनीयं। कारणं वसुधा वसुसम्पूर्णा, वसुसम्पूर्णा धनसम्पूर्णा वसुधा भूमि मयाद्य लब्धा, किम् अन्येन? अन्येन किं मया इदानीं साधनीयमिति सोऽपि अलसः भवति, किमपि अग्रे न करोति। अग्रितः किम्? अग्रे किमस्ति? तत्र चतुर्थः अस्ति परिचितग्राहक आगमः। परिचितग्राहकागमेषु कथं भवति? परिचितमागच्छन्तं ग्राहकम् उत्कण्ठया विलोक्य असौ हृष्यति तद्वन् अनुलुब्धौ यत् पुत्रेण जातेन इति। तत्र किमस्ति? परिचितम् आगच्छन्तं परिचितं ग्राहकम् उत्कण्ठया असौ विलोक्य, यः व्यापारी परिचितम् आगच्छन्तं ग्राहकम् उत्कण्ठया विलोक्य, बहु उत्कण्ठया सः पश्यति, बहु उत्कण्ठया दृष्ट्वा किं करोति? सः ग्राहकम् उत्कण्ठया विलोकयति, तद्वद् अनुलुब्धः हृष्यति। तदनन्तरं सः किं करोति? ग्राहकस्य धनविषये लुब्धः भूत्वा किं करोति? हृष्यति। तद्धनलुब्धः कथं भवति? यत् पुत्रेण जातेन, अरे तस्य तु जातेन पुत्रेण यथा तथा तदीयेन धनेन अयं सन्तुष्यति। अपरस्य धनं यदा पुरतः आगच्छति तत् स्वीकरण स्वपुत्रः जातः इव आनन्दः भवति तस्य। पुनः पञ्चमः कः? मिथ्याक्रय कथनमिति। पूर्णापूर्णे माने परिचितजनवञ्चनं तथा नित्यं मिथ्याक्रयस्य कथनं प्रकृतिरियं स्यात्
किरातानाम् इति तत् किरातानां स्वभावः कथं भवति तत्र पूर्णापूर्णैः मानैः परिचितजनवञ्चनं तत्र वञ्चनमेव अस्ति अर्थात् पूर्णापूर्णे माने अर्थात् पूर्णमानम् अपूर्णमानं पूर्णापूर्णे माने परिचितजनवञ्चनं तथा नित्यं मिथ्याक्रयस्य कथनं प्रकृतिरितियं स्यात् कस्य इयं किरातानां प्रकृतिः स्यात् एवं करोति चेत् तत् किरातप्रवृत्ति वनेचरप्रवृत्तिः अस्ति इति वदति तुलादिमानसाधनैः तोलनावसरे कपटतया परिचितानामपि जनानां वञ्चनं मिथ्यामूल्यस्य कथनं च किरातानाम् इति उच्यते अत्र किराटानाम् इत्यपि अस्ति अर्थात् वैश्यानां स्वभावः तदनन्तरं पुनः अन्तिमं षष्ठं किमस्ति तत् किञ्चित् इंट्रेस्टिंग अस्ति द्विगुणं त्रिगुणं वित्तं भाण्डक्रय विचक्षणाः प्राप्नुवन्ति उद्यमान् लोका दूरदेशान्तरं गताः इति तस्य दूरदेशान्तरं गताः भाण्डक्रिय विचक्षणाः लोकाः उद्यमात् द्विगुणं त्रिगुणं वित्तं प्राप्नुवन्ति इति अर्थात् कथं कीदृशं दूरदेशान्तरं गताः यदा अन्य दूरदेशं प्रति गत्वा भाण्डक्रय विचक्षणाः भाण्डानि आनयन्ति वस्तूनि तस्य विक्रयणं करोति अनन्तरम् अपरत्र गच्छति एवं यत् करोति ते वस्तुतः द्विगुणं त्रिगुणं सम्पादयन्ति इत्याशयः अर्थात् दूरदेशं गत्वा ततः भाण्डानि आनीय स्वदेशे विक्रयणं ये कुर्वन्ति ते स्वदेशात् भाण्डानि नीत्वा दूरे देशान्तरणं विक्रयं कुर्वन्ति ते च उभयतापि भवति इतः नयन्ति तत्र विक्रयणं कुर्वन्ति ततः आनयन्ति अत्र विक्रयणं कुर्वन्ति उभौ अपि तस्मात् उद्यमात् द्विगुणं त्रिगुणं वा धनं प्राप्नुवन्ति तदपि एकमस्ति तन्नाम ते वाणिज्ये अत्यधिकं लाभं प्राप्नुवन्ति इत्यर्थः इति षट्प्रकारकाः व्यापाराः तत्र उक्ताः तदनन्तरं पुनः अग्रे सः वदति इत्येवं सम्प्रधार्य मधुरागामीनि भाण्डानि आदाय शुभायां तिथौ गुरुजनानुज्ञातः सुरथादिरूढः प्रस्थितः अर्थात् इदानीं कथमस्ति सः इदानीं सर्वं सिद्धं कृतवान् सर्वं सिद्धं कृत्वा इदानीं सः किं यदा विक्रयणार्थं एतत् सर्वम् इत्येवं सम्प्रधार्य एवं मनसि विचार्य एवं सम्प्रधार्य इत्युक्ते पूर्वोक्तप्रकारेण विचार्य मधुरागामीनि भाण्डानि आदाय मधुरानगरे येषां विक्रयणं करणीयं तानि भाण्डानि आदाय शुभायां तिथौ इति शुभतिथौ गुरुजनानाम् अनुज्ञां प्राप्य गुरुजनानुज्ञातः गुरुजनानाम् अनुज्ञां प्राप्य सुरथारूढः उत्तमं रथम् अधिरूढः प्रस्थितः सः आरूढः सन् प्रस्थितः किमर्थं तस्य इदानीं भाण्डक्रयः इति व्यवसायं कर्तुं सः निश्चितवान् देशान्तरात् भाण्डानयनम् इति व्यवसायं कर्तुं निश्चितवान् एषः अस्माकं वणिक्पुत्रस्य इदानीं तथा सः निर्णयं कृतवान् तस्य नाम अस्ति किं वर्धमानकः इति अर्थात् वर्धमानकः इति प्रस्थितः तस्य च मङ्गलवृषभौ सञ्जीवक नन्दकनामानौ गृहोत्पन्नौ धुर्वोढारौ स्थितौ इति अर्थात् यानस्य पुरतः तस्य गृहे तत्र किमस्ति मङ्गलवृषभौ इत्युक्ते मङ्गलवृषभौ इति तत्र उत्तम सर्वगुणयोग्याः सर्व जातौ प्रवृद्धौ इति तत्र तस्यैव गृहे जातः मङ्गलवृषभौ इति सर्वलक्षणयुक्तौ वृषभौ तस्य तयोः नाम सञ्जीवकः नन्दकः इति नामद्वयं सञ्जीवक नन्दकनामानौ गृहोत्पन्नौ अर्थात् ते क्रयणं कृत्वा आनीतवन्तौ न गृहोत्पन्नौ इत्युक्ते तस्य गृहे जातौ इति प्रवृद्धौ धूर्वोढारौ स्थितौ इति धूर्वोढारौ इत्युक्ते तत्र तस्य
एवं एवं तत्र तौ किं भवति तस्य बलिष्ठौ इति धूर्वोढारौ स्थितौ इति तद्भारं पूर्णम् ऊढुं समर्थाः तौ द्वौ गृहोत्पन्नौ धूर्वोढारौ स्थितौ इत्यर्थः। तौ पुरतः आगत्य नियुक्तौ अभवताम् इत्यर्थः। धूर्वोढारौ स्थितौ अर्थात् धूर्वशब्दस्य तद् किं वदामः रथवाहने नियुक्तौ इत्यर्थः। तत्र तयोरेकः सञ्जीवकाभिधानः यमुनाकच्छमवतीर्णः सन् पङ्गपूरम् आसाद्य कलितचरणः युगभङ्गं विधाय निशसाद इति अस्ति। तत्र तत्र किमस्ति एवं जातं तत्र काचित् समस्या जाता। तयोरेकः किं तस्य नाम सञ्जीवकः इति अभिधानः। सञ्जीवकः नाम सः किं तस्य अभवत् सः यमुनाकच्छम् अवतीर्णः। यमुनायाः तत्र तीरे यदा किञ्चित् तत्र प्रदेशः पङ्गप्रदेशः तत्र पङ्गप्रदेशे सः अवतीर्णः तत्र किं जातम् इत्युक्ते यमुनाकच्छम् अवतीर्णः सन् यमुनायाः समीपे गच्छन्तः आसन् तदा सञ्जीवकनामकस्य वृषभस्य किं जातं पादाः यमुनाकच्छम् अवतीर्णः सन् पङ्गपूरमासाद्य इत्युक्ते वृषभस्य पादाः नदीतीरस्थे पङ्गे पङ्गपूरमस्ति पङ्गानां समूहः तत्र जलयुक्तं तत्र पङ्गे लग्नः अभवत्। पङ्गे पङ्गपूरमासाद्य कलितचरणः जातः अर्थात् तस्य पादाः तत्र पङ्गे लग्नाः अभवन्। पङ्गे लग्नाः भूत्वा तत्र किं जातं तेन युगभङ्गं विधाय तत्र युगमस्ति तत्र वृषभद्वयम्। तर्हि वृषभद्वयाद् एकस्य युगभङ्गं विधाय अर्थात् तत्र किं रथस्य युगस्य त्रोटनं कृत्वा इत्यर्थः। रथभङ्गं विधाय इत्युक्ते युगम् अत्र वृषभयुगम् अस्ति ततः एकस्य तत् युगमस्ति तद् भङ्गं विधाय इत्युक्ते किं वदामः तत्र युगस्य त्रोटनं कृत्वा किं जातं तत्रैव निशसाद इत्युक्ते पतितवान् इत्यर्थः। सद् धातु अस्ति सद् धातु तत्र नि उपसर्गपूर्वक सद् धातोः लिट् परस्मैपद लिट् तत्र प्रथमपुरुष एकवचनं भवति निशसाद इति प्रयोगः भवति। अर्थात् तत्र पतितवान् इति अथवा उपविष्टः इत्यादि अर्थः। उपविष्टापेक्षया पतितवान् इति अर्थं स्वीकुर्मः। अथ तं तदवस्थम् आलोक्य वर्धमानः परं विषादम् अगमत्। अरे एतस्य वृषभस्य अवस्थां दृष्ट्वा तं तदवस्थाम् आलोक्य इदानीं पङ्गे मग्नः सः युगभङ्गः जातः पतितः तत्र कष्टं जातम् इदानीं। तर्हि अथ तं अवस्थाम् आलोक्य वर्धमानः परं विषादम् अगमत्। अत्यन्तं दुःखम् अनुभूतवान्। परं विषादम् अनुभूतवान् अगमत् विषादावस्थां प्राप्तवान् विषादम् अगमत् इत्यर्थः। अत्यन्तं दुःखं प्राप्नोति इत्यर्थः। तदनन्तरं किं जातं तदर्थं च स्नेहार्द्रहृदय स्त्रीरात्रं प्रयाणभङ्गम् अकरोत्। सः पश्यतु तस्य कृते तस्मिन् सन्दर्भे कर्दमप्रदेशे सः पतितः। तदर्थं नाम वृषभार्थं स्नेहार्द्रहृदयः अत्यन्तस्नेहहृदयेन त्रिरात्रं प्रयाणभङ्गम् अकरोत्। प्रयाणभङ्गं कृत्वा तिस्रः रात्रिः तत्रैव यापितवान् इत्यर्थः। तत्रैव तस्य परिपालनं कृत्वा स्थितवान् इत्यर्थः। तस्य सञ्जीवकस्य वृषभस्य तत्र शुश्रूषां कृत्वा तत्र सेवां कृत्वा सः तत्र स्थितवान्। प्रयाणभङ्गम् अकरोत् इति प्रयाणं तत्र स्थगितवान्। अथ तं विषण्णमालोक्य सार्थिकैः अभिहितम्। अरे एतस्य अवस्था बहु कष्टकरा अस्ति एतस्य अस्माकं श्रेष्ठिनः। तर्हि तस्य विषण्णम् आलोक्य तस्य दुःख अवस्थां दृष्ट्वा
सार्थिकैः अभिहितं। सार्थिकैः इत्युक्ते सहचरैः इत्यर्थः, सहयात्रिणः। सार्थिकाः इत्युक्ते सहचारिणः इत्यर्थः। सार्थकैः अभिहितं। किम् अभिहितं? भो श्रेष्ठिन् किमेवं वृषभस्य कृते सिंहव्याघ्रसमाकुले बहु अपाये अस्मिन् वने समस्तसार्थस्त्वया सन्देहे नियोजितः इति। तत्र किञ्चित् एतस्य मनः किञ्चित् परिवर्तनं कर्तुं प्रयत्नं करोति। स पृच्छन्ति ते, भो श्रेष्ठिन् किमेवं वृषभस्य कृते, अरे एकः वृषभः एषः, एतस्य कृते सिंहव्याघ्रसमाकुले, अत्र सिंहव्याघ्रादयः हिंसप्राणिनः सन्ति, अत्र सिंहव्याघ्रादयः हिंसप्राणिनः सन्ति। तर्हि तादृशे व्याकुले समूहे बह्वपाये इत्युक्ते अन्यविधाः अपि बहवः अपायाः सन्ति तत्र। तर्हि तादृशे बह्वपाये अस्मिन् वने समस्तसार्थः इति। समस्तसार्थः इत्युक्ते पूर्ण वणिक् समूहेन सह। सार्थः इत्युक्ते यत्र यत्र भवन्तः जानन्ति सार्थः इति शब्दस्य कः अर्थः? एवं वस्तूनि स्वीकृत्य अन्यत्र गत्वा ये विक्रयणं कुर्वन्ति ते सार्थवाहकाः। तर्हि ते यद् नयन्ति सः सार्थः इति उच्यते। इत्युक्ते तत्र विक्रयणार्थं यत्किमपि नयति तस्य पूर्वकाले तस्य नाम अस्ति सार्थः इति। सार्थः इति इतः तत्र गत्वा विक्रयणं यत् करोति तस्य नाम। तर्हि तत्र समस्तसार्थः अर्थात् पूर्णसार्थेन सह तत्र विक्रयणवस्तुभिः सह त्वया सन्देहे वयम् अत्र सन्देहे भवता वयं सन्देहे नियोजितः। वयं सर्वे इत्यर्थे वयम् अहम् इति सः उक्तवान्। किमर्थम्? अथवा भवान् भवन्तमेव सन्देहे नियोजितः इत्यपि अर्थः तत्र। त्वया त्वं सन्देहे नियोजितः अर्थात् गन्तव्यं वा न गन्तव्यं वा, गन्तव्यं वा न गन्तव्यं वा इति तत्र सन्देहे नियोजितः। इदानीं तत्र सः एकः वदति, सुभाषितमस्ति एतद् वस्तुतः। तत्र अत्र ये श्लोकाः भवन्ति ते सर्वे नीतिश्लोकाः भवन्ति। एते सर्वे भवन्तः अन्यत्र सर्वत्र प्रयोक्तुं शक्नुवन्ति। तेन कारणेन एतेषां श्लोकानाम् एकया दृष्ट्या कण्ठस्थीकरणम् अग्रे पाठेयं भवति अस्माकं कृते। तेन यदा पश्यतु अत्र सः एकं श्लोकं वदति, एकं न्यायं तत्र दर्शयति। पश्यतु, न स्वल्पस्य कृते भूरि नाशयेन्मतिमान् नरः एतदेवात्र पाण्डित्यं यत् स्वल्पात् भूरिरक्षणम् इति। पश्यतु, यत् स्वल्पात् भूरिरक्षणं पाण्डित्यम् इति। न स्वल्पस्य अहम् अन्वयं वदामि, मतिमान् नरः, बुद्धिमान् नरः स्वल्पस्य कृते भूरि न नाशयेत्। भूरि न नाशयेत्। मतिमान् नरः किं न करोति? स्वल्पस्य कृते भूरि न नाशयेत्। न सः बुद्धिमत्त्वं नास्ति तत्र। कथमस्ति? स्वल्पात् भूरिरक्षणम्, अल्पात् अधिकस्य रक्षणं। किम्? एतदेव अत्र पाण्डित्यम्। एतादृशसन्दर्भे पाण्डित्यं नाम तद्भवति, स्वल्पात् भूरिरक्षणम् इति। तत्र एक सुभाषितमस्ति, नीतिश्लोकः। पश्यतु, न स्वल्पस्य कृते भूरि नाशयेन्मतिमान् नरः एतदेवात्र पाण्डित्यं यत् स्वल्पात् भूरिरक्षणम् इति। स्वल्पात् भूरिरक्षणम् इति अस्ति। अथ असौ अग्रे गच्छामः। अथ असौ तावदवधार्य सञ्जीवकस्य रक्षापुरुषान् निरूप्य अशेषसार्थं नीत्वा प्रस्थितः। एतेन वाक्येन तस्य श्रेष्ठिनः मनसि किञ्चित् गडबड अभवत्। श्रेष्ठी किञ्चित् विचलितः। सः किं कृतवान्? असौ तावत् तदवधार्य, तत् सः ज्ञातवान्। इदानीं तेन किं करोति? अवधार्य तद् वर्धमानकः, वर्धमानकः इति तस्य नाम। वर्धमानकः तदवधार्य इत्युक्ते तेषां वचनं श्रुत्वा परन्तु सः त्यक्त्वा न गतवान्। स्वसञ्जीवकस्य रक्षापुरुषान् निरूप्य तेषां सङ्घात् द्वित्रिजनान् स्वीकृत्य सापि सत्यमिति चिन्तितवान्। इदानीम् अत्र स्थित्वा किं करणीयं? गन्तव्यमेव। तर्हि सः किं कृतवान्?
तत्र रक्षापुरुषान् निरूप्य सञ्जीवकस्य रक्षणाय काश्चित् रक्षापुरुषान् नियोज्य अशेषसार्थम् अर्थात् किं नियोज्य सर्वमपि वणिक् समूहं स्वीकृत्य प्रस्थितः। सः प्रस्थितवान् तदा। अतः रक्षापुरुषः अपि बह्वपायं तद्वनं विदित्वा सञ्जीवकं परित्यज्य पृष्ठतः गत्वा अन्येद्युः तं सार्थवाहं मिथ्या आहुः। एते रक्षापुरुषाः अपि इदानीन्तन सेवकाः, शासकीय सेवकाः इव सन्ति। ते अपि किं कृतवन्तः, रक्षापुरुषाः अपि बह्वपायं तद्वनं विदित्वा, अर्थात् एतस्मिन् वने स्थितिः एकस्य वृषभस्य कृते स्थितिः अस्माकं जीवनस्य हानिः भवति इति ते ज्ञातवन्तः। बह्वपायं तद्वनं विदित्वा अत्र वने बहवः अपायाः सन्ति इति ज्ञात्वा ते किं कृतवन्तः, स्नात्वा तत्र अत्र अवस्थानं न उचितम् इति मत्वा, अर्थात् पुणे वने स्थितिः उचितं न इति मत्वा किं कृतवन्तः, सः किं कृतवान् इत्युक्ते पश्यतु, परित्यज्य पृष्ठतः गत्वा, अर्थात् तेन सार्थवाहकेन सह पृष्ठतः गत्वा किम् उक्तवन्तः, तत्र गत्वा तेषां समीपं गतवन्तः। गत्वा अन्येद्युः इत्युक्ते अग्रिमे दिवसे, अन्येद्युः तं सार्थवाहं मिथ्या आहुः। तेषां समीपं गत्वा सार्थवाहं मिथ्या आहुः, असत्यम् उक्तवान्। किम् उक्तवान्, तमुद्दिश्य एवम् उक्तवान्, स्वामिन् मृतोऽसौ सञ्जीवकः। अरे सञ्जीवकः मृतः, न मृतः सः, एतौ भयेन पलायिताः एते। तत्र गत्वा वदन्ति मृतोऽसौ सञ्जीवकः, अस्माभिस्तु सार्थवाहस्य अभीष्ट इति मत्वा वह्निना संस्कृतः। कथम् असत्यं वदन्ति, सार्थवाहस्य अभीष्टमिति कृत्वा सार्थवाह स्वामिन् सः वृषभः सञ्जीवकः मृतः, वयं तु भवान् तस्य अग्निसंस्कारम् इच्छति इति कृत्वा, पश्यतु, सार्थवाहस्य अभीष्टमिति मत्वा वह्निना संस्कृतः, अर्थात् वह्नौ वयं तस्य दाहकर्म अपि वयं कृतवन्तः। तच्छ्रुत्वा सार्थवाहः अर्थात् वर्धमानः सार्थवाहः कृतज्ञतया स्नेहार्द्रहृदयः, बहु कृतज्ञता जाता, अरे मम सेवकाः बहु उत्तमं कृतवन्तः, तस्य वृषभस्य सेवां कृतवन्तः, सः वृषभः मृतः, तस्य अग्निसंस्कारोऽपि कृतः इति कृतज्ञतया स्नेहार्द्रहृदयः, स्नेहेन आर्द्रहृदयः, द्रवीभूतहृदयः, तस्य ऊर्ध्वदेहिकक्रिया वृषोत्सर्गादिकाः सर्वाः चकार, अर्थात् सर्वाः तस्य वृषभस्य कृते तत्र पूर्ण कीदृशक्रियाः कृताः, अर्थात् तस्य किं वदामः, ऊर्ध्वक्रियाः ऊर्ध्वदेहिकक्रियाः इत्युक्ते यदा मरणानन्तरक्रियाः इत्यर्थः। ऊर्ध्वदेहिकक्रियाः नाम मरणानन्तरक्रियाः अपि कीदृशाः, यदा वृषभस्य मरणं भवति चेत् वृषोत्सर्गादिकाः क्रियाः इति, धर्मवृषभमोचनम् इति काचित् क्रिया अस्ति, धर्मवृषभमोचनम् इत्युच्यते। तद् एक अन्त्यक्रिया अस्ति, अन्त्यसंस्कारानन्तरं क्रियमाणा काचित् क्रिया अस्ति, धर्मवृषभमोचनम् इति। तादृश उत्तरक्रियासु अन्यतमं भवति एतत्। उत्तरक्रियासु एकः भागः अस्ति, ये श्राद्धादिकं कुर्वन्ति ते जानन्ति, वृषोत्सर्गादिकाः सर्वाः चकाराः। तत्र पश्यतु, इदानीं सः तत्र भागः समाप्तः। इदानीं वयं वनं प्रति आगच्छामः। सञ्जीवकस्य का कथा इति पश्यामः। सञ्जीवकोऽपि आयुष्येषतया यमुनासलिलमिश्रैः शिशिरतरवातैः आप्यायितः शरीरः कथञ्चिदुत्थाय यमुनातटम् उपपेदे इति। अर्थात् उपपेदे, कुत्र उपपेते सः, तत्र किमस्ति, इदानीं तस्य मरणं तु न जातमस्ति, तस्य आयुः इतोपि अस्ति। सञ्जीवकः अपि आयुष्येषतया, सञ्जीवकस्य आयुः न समाप्तमासीत्। सः किं कृतवान्, तस्य किं जातं, यमुनासलिलमिश्रैः, अर्थात् तत्र यमुनाजलेन मिश्रिताः, सः न मृतः,
यमुनाजलेन मिश्रिताः शिशिरवातैः अर्थात् शिशिरवातैः शीतलवातैः शिशिरवातैः शीतलाः वायवः यदा तदुपरि अवहन् तैः तस्य शरीरं सन्दर्पितं तेन किं जातं संवर्धितं च अभूत् अर्थात् शिशिरतर वातैः आप्यायितः शरीरः कथंचित् उत्थाय सः कथंचित् ततः उत्थाय यमुना नद्याः तीरं प्राप्तवान् इति अर्थात् कर्दमप्रदेशात् सः उत्थितः कथंचित् उत्थाय यमुना तटम् उपपेदे इति उपपेदे इति कश्चन शब्दः अस्ति तत्र पद धातु भवति तस्य उपपेदे इत्यस्य वस्तुतः तत्र पद धातु भवति पद्यते इति शब्दः अस्ति पद्यते इति वस्तुतः तस्य अर्थः यदा चलति तत्र उपपेदे इत्युक्ते सः तत्र उपविष्टः इत्यर्थः एकया दृष्ट्या पद्यते इत्यस्य पदधातोः लिट् लकारस्य प्रयोगः उप इति उपसर्गः उपपेदे यमुनातटं प्राप्तवान् इति वदतु अन्यथा तत्र आगत्य उपविष्टः इति तथा तस्य एवम् अर्थः भवति तर्हि तत्र सः एवम् आगतवान् इति आशयः तत्र तावत्पर्यन्तं तदनन्तरं पुनः किम् अभवत् इति पश्यामः अग्रे तर्हि तत्र इदानीं सः किं जातं तस्य तत्र पश्यतु तत्र मरतकसदृशानि बालतृणाग्राणि भक्षयन् कतिपयैः अहोभिः हरवृषभ इव पीनः कगुत्मान् बलवास्तसंवृत्तः तत्र किमस्ति यमुनातीरे मरतकसदृशानि मरतक इति किं वदति मणि हरितवर्णस्य मणि भवति तद् मरतकम् इति एमराल्ड् इति इंग्लिश भाषायां मरतकसदृशानि बालतृणाग्राणि अर्थात् तत्र बालतृणानि भवन्ति बालतृणाग्राणि भक्षयन् सम्यक् खादित्वा तत्र किं बालतृणानि सम्यक् प्रवृद्धानि आसन् तेषाम् अग्रभागाः कीदृशाः मरतकमणयः इव शोभन्ते स्म मरतकमणयः इव शोभन्ते स्म सः तान् एव खादन् कश्चिदेव दिनैः तथा सः किं जातः कगुत्मान् इति कगुत्मान् कगुतं नाम वृषभस्य उपरि पृष्ठभागे यः भागः उन्नतः भवति तस्य कगुत् इत्युच्यते कगुत्मान् तद् लक्षणमस्ति उत्तमवृषभस्य लक्षणमस्ति सः कगुत्मान् भवति अनन्तरं बलवांश्च संवृत्तः सः बलवान् अपि अभवत् बलवांश्च संवृत्तः प्रत्यहं वल्मीकशिखराग्राणि शृङ्गाभ्यां विदारयन् गर्जमानः आस्ते इदानीं तस्य महती शक्ति प्राप्ता तर्हि सः कथम् अभवत् इदानीं तत्र पश्यतु हरवृषभ इव पीनः जातः हरवृषभः इति नन्दी हरस्य वृषभः नन्दिकेश्वरः हरस्य वृषभ इव पीनः कगुत्मान् बलवास्तसंवृत्तः प्रत्यहं वल्मीकशिखराग्राणि शृङ्गाभ्यां विदारयन् तत्र वल्मीकाः भवन्ति वल्मीकाः इति तत्र वल्मीकानां शिखराग्राणि शृङ्गाभ्यां विदारयन् गर्जमानः अस्ति बहु गर्जनं करोति स्वशृङ्गाभ्यां विदारयन् तत्र सः बहु गर्जति स्म इति तस्य आशयः तर्हि एवम् उक्त्वा तेन कारणेन तत्र एवम् उच्यते साधु च इदम् उच्यते साधु च इदम् उच्यते हरिः ओम् कृपया क्षम्यताम् यतोहि अस्माकम् एकनिमिषः एव अवशिष्टः इदानीम् एषा अस्याः मीटिंग् समाप्य